ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तः शान्तः शान्तिः। नत्वा श्रीभारती तीर्थ विद्यारण्यमुनीश्वरौ श्री भारती विद्यारण्यमुनीश्वरो अधीमहे पञ्चदशीं कैवल्यपदसिद्धये अधीमहे पंचदशी कैवल्यपदसिद्धये। पंचमहाभूत विवेक प्रकरणस्य 83तम श्लोकः। ननु सद्वस्तु पार्थक्यात् असत्त्वं चेत् तदा कथम्। ननु सत्त्वसत्त्वादसत्त्वं चेत् तदा कथम्। अव्यक्तमाया वैषम्यात् अमायामयतापिनो। अव्यक्तमाया वैषम्यादमायामयतापिनो निस्तत्त्वरूपतैवात्र मायात्वस्य प्रयोजिका। प्रयोजिका सा शक्ति कार्ययोस्तुल्या व्यक्ता व्यक्तत्वभेदिनः।
सा षष्टिकार्ययो कार्यो तुल्या व्यक्तमेतद्वेदिनः वेदिनोः द्वितीय द्विवचनं व्यक्ता व्यक्तत्व वेदिनोः इति षष्ठी विभक्तिः द्विवचनरूपम्। मिथ्यात्व निश्चये विलक्षणत्वं विलक्षणत्वस्य हेतुत्वं न भवति। मिथ्यात्व निश्चये विलक्षणः हेतुः न भवति। विलक्षणत्वात् मिथ्या अथवा विलक्षणत्वात् सत्यत्वम् अपि। विलक्षणत्वात् सत्यम् इति वक्तुं न शक्यते। अत्र शिष्येन प्रश्नः कृतः। विलक्षणत्वात् सतः आकाशः पृथक् भिन्नः सत् सत्यं सद्वस्तुनः धर्मः अस्तित्वं सत्यत्वम्। आकाशः सतः भिन्नः अतः मिथ्या इति पूर्वमुक्तम्। आकाशः भिन्नः सतः भिन्नः इत्युक्ते आकाशः असत् इति प्रतीयमानं भासमानम् असत् इति पूर्वमुक्तम्। न तु विलक्षणत्वात् आकाशः असत् इति उक्तम्। आकाशस्य नित्यत्व रूपत्वम् अस्ति अतः आकाशः मिथ्या इति एव उक्तम्। सतः विलक्षणः अस्तु भवतु। तेन कारणेन आकाशस्य मिथ्यात्वं न उच्यते। आकाशस्य निस्तत्व रूपत्वम् अस्ति अतः किमर्थं मायायाः कार्यत्वात् अतः आकाशः मिथ्या इति। अतः विलक्षणत्वात् यदि विलक्षणः अत्र शिष्येन सतः शिष्येन अवगमनम् एतावत् भवति। गतवर्गे दृष्टवन्तः। सतः भिन्नः आकाशः अतः आकाशः भिन्नः विलक्षणः अतः आकाशः असत् इति उक्तम्। आकाशात् भिन्नः वायुः वियतः भिन्नः वायुः अतः वायुः सत्यं वायोः सत्यत्वम् अस्ति इति प्रतिपक्ष शिष्यस्य प्रतिपक्ष हेतुः अस्ति, आभास हेतुः अस्ति। तद् निवारणार्थमेव अत्र आचार्येण उक्तः अस्ति। विलक्षणत्वं न हेतुः भवति। सत्यत्व निश्चये भिन्नत्वात् सत्यं विलक्षणत्वात् सत्यम् अथवा विलक्षणत्वात् मिथ्या इति वक्तुं न शक्यते। सतः आकाशः भिन्नः विलक्षणः विलक्षणत्वम् अस्ति आकाशस्य सतः, तर्हि अतः एव मिथ्या। विलक्षणः अतः इत्युक्ते सत् न भवति। सत् ब्रह्म एव सत् सद्वस्तु तस्य सत् एव सत्यत्वम् अस्ति। आकाशस्य मिथ्यात्वम् अस्ति, न तु विलक्षणत्वात्। निस्तत्वरूपत्वात् आकाशस्य विलक्षणत्वम् उक्तमस्ति। अतः अत्र शिष्येन यत् अवगमनं भवति, सत्यत्वनिश्चये विलक्षणत्वम् एव हेतुः अतः विलक्षणत्वात् वायोः सत्यत्वम् अस्ति इति उक्तम् अस्ति। तत् आचार्यः तं प्रतिपक्षहेतुं निवारयति। कथम्?
विलक्षणत्वस्य हेतुत्वं नास्ति मिथ्यात्वनिश्चये सत्यत्वनिश्चये मिथ्यात्वनिश्चये सत्यत्वनिश्चये अपि मिथ्यात्वनिश्चये कः हेतुः भवति मिथ्यात्वनिश्चये निष्ठत्वरूपत्वं निष्ठत्वरूपता रूपत्वम् एव हेतुः भवति सतः माया शक्तिः भिन्नः अव्यक्तमाया अव्यक्तमाया तो निष्ठत्वरूपता अतः मिथ्या निष्ठत्वरूपता माया आकाशः वायुः इत्यादि एते तु मायायाः कार्याणि कार्यभूताः एते माया कार्यभूताः व्यक्तमायायाः व्यक्तमाया इति वक्तुं शक्यते व्यक्तमाया अव्यक्तमाया इत्युक्ते कारणमाया कारणीभूता माया कार्यभूता माया तु भूतानि पंचभूतानि पंचभौतिकानि इति व्यक्तमाया सतः अव्यक्तमाया भिन्नः अतः न मिथ्यात्वम् मायायाः निष्ठत्वरूपता अस्ति अतः अव्यक्तमाया मिथ्या इति अव्यक्तमाया इति मायाशक्तिः शक्तेः मायाशक्तेः कार्याणि तत्र वैषम्याया अव्यक्तमायायाः वैषम्यं नास्ति तत्र सजातीयभेदः एव अस्ति तयोः मध्ये अतः अव्यक्तमायायाः यदि व्यक्तमाया भिन्ना अस्ति तथापि मिथ्या एव विलक्षणत्वात् व्यक्तमायायाः सत्यत्वं कथम् आपद्यते इति आचार्येण उक्तमस्ति निष्ठत्वरूपता एव अत्र मायात्वस्य प्रयोजिका भवति निष्ठत्वरूपत्वम् आकाशः मायाकार्यत्वात् कारणीभूत माया निष्ठत्वरूपता अतः आकाशस्य निष्ठत्वरूपत्वं मिथ्यात्वं तद्वदेव अत्रापि वायुः अपि मायाकार्यत्वात् अव्यक्तमायायाः निष्ठत्वरूपता अस्ति अतः व्यक्तमाया रूप वायोः अपि मिथ्यात्वम् अस्ति अतः सत्यत्वनिश्चये अथवा मिथ्यात्वनिश्चये अपि विलक्षणत्वस्य हेतुत्वं नास्ति तर्हि कस्य कः हेतुः भवति निष्ठत्वरूपत्वमेव हेतुः भवति येन हेतुना एव मिथ्यात्वम् अव्यक्तमाया वैषम्यात् अमायामयताम् इत्युक्ते सत्यत्वम् आपद्यते वायोः इति शिष्येन प्रश्नः कृतः तत् आचार्येण उक्तम् अस्ति 84तम श्लोके निष्ठत्वरूपता एव अत्र मायात्वस्य प्रयोजिका भवति मायात्वस्य इत्युक्ते मिथ्यात्वस्य प्रयोजनं निष्ठत्वरूपे एव वर्तते निष्ठत्वरूपत्वम् एव मायामयत्वस्य मिथ्यात्वस्य हेतुः भवति अतः शक्ति कारणम् अव्यक्तमाया कार्य व्यक्तमाया इत्युक्ते आकाशः वायुः इत्यादि भूतानि भौतिकानि अपि तयोः कः भेदः अस्ति तयोः मध्ये सजातीय भेदः एव अस्ति सजातीय भेदः यथा गतवर्गे अपि उदाहरणं दृष्टम् आम्रवृक्षात् नारिकेलवृक्षः भिन्नः विलक्षणः विलक्षणत्वात् आम्रवृक्षात् नारिकेलः अपि वृक्षः एव आम्रवृक्षात् नारिकेलवृक्षः भिन्नः विलक्षणः पृथक् भवति
तेन तेन किं भवति? नारिकेलवृक्षस्य अवृक्षत्वम् आपद्यते वा? न। आम्रवृक्षः अपि वृक्षः, तस्मात् भिन्नः नारिकेलः, नारिकेलवृक्षः अपि वृक्षः एव। कथं यदि विलक्षणत्वम् अस्ति, यद्यपि विलक्षणत्वम् अस्ति, तथापि तेन हेतुना नारिकेलवृक्षस्य अवृक्षत्वं न आपद्यते किल? तद्वदेव रामः अस्ति, कृष्णः अस्ति, रामात् भिन्नः कृष्णः, रामः मनुष्यः, रामात् भिन्नः कृष्णः, कृष्णस्य अमनुष्यत्वम् आपद्यते वा? न। कृष्णः अपि मनुष्यः। कः भेदः अस्ति तयोः, रामकृष्णयोः मध्ये? कीदृशः भेदः? सजातीयभेदः एव अस्ति। वृक्षयोः मध्ये, आम्र नारिकेल वृक्षयोः मध्ये अपि सजातीयभेदः। सजातीय वस्तुषु भेदाः सन्ति एव, भवन्ति एव। तद्वदेव अत्रापि माया, अव्यक्तमाया, कारणीभूत अव्यक्तमाया, मायाशक्तेः तथा माया कार्यस्य, तयोः तयोः भेदः अस्ति एव। तेन कारणेन भेदः विलक्षणेन, विलक्षणत्वेन माया कार्यत्वस्य सत्यत्वं न आपद्यते। मायाशक्तिः तथा माया कार्याणि, तयोः तुल्यत्वम् एव अस्ति। कः भेदः? व्यक्त अव्यक्तत्वम् अस्ति तयोः मध्ये, तदेव भेदः अस्ति। भेदः व्यक्त अव्यक्तत्व भेदिनोः शक्तिकार्ययोः, अव्यक्त माया व्यक्त माया माययोः समाना एव अस्ति, तुल्या एव अस्ति। तयोः मध्ये भेदः, तयोः मध्ये मिथ्यात्वं समान एव। मायात्वस्य प्रयोजिका निस्तत्वरूपता तुल्या एव भवति। तयोः मध्ये, तयोः निस्तत्वरूपता तुल्या एव, समाना एव भवति। अतः यदि आम्रवृक्षः वृक्षः, तर्हि नारिकेलवृक्षः अपि वृक्षः एव। सजातीयभेदः अस्ति, न तु विजातीय। किन्तु अत्र दाष्टान्ते सद्वस्तु तथा माया, तयोः मध्ये विजातीय न तु समान जातो वर्तते किल, जातीय भेदः। अतः विलक्षणत्वात् कथं सत्यत्वम् आपद्यते माया कार्यस्य? न इति आचार्येण स्पष्टरूपेण उक्तम्। अतः व्यक्ताव्यक्तत्व भेदिनोः तयोः शक्तिकार्ययोः, शक्ति इत्युक्ते अव्यक्तमाया, कार्य इत्युक्ते व्यक्तमाया, तयोः का तुल्या भवति? निस्तत्वरूपता एव अत्र मायात्वस्य प्रयोजिका। अतः सा एव, सा इत्युक्ते निस्तत्वरूपता तुल्या भवति इति उक्ता अस्ति। व्यक्त इत्युक्ते दृश्य, अव्यक्त इत्युक्ते अदृश्य। अव्यक्तमाया अदृश्य, न दृश्य योग्य अव्यक्तत्वात्। व्याकृत बीजं माया। अतः अव्यक्तत्वम् अदृश्यत्वम् अस्ति अव्यक्तमायायाः। व्यक्त इत्युक्ते दृश्य, व्यक्तमायायाः अदृश्यत्वम् अस्ति। अतः माया भवतु अदृश्या वा दृश्या वा, तयोः निस्तत्वरूपता तुल्या एव, समाना एव। अतः समान हेतु समानता अस्ति, निस्तत्वरूपत्व दृष्ट्या समानता अस्ति तयोः मध्ये। अतः यदि शक्तेः मिथ्यात्वम् अस्ति, तर्हि माया कार्यत्वस्यापि मिथ्यात्वम् अस्ति इति निश्चितं भवति। अतः आकाशाद् वायुः यद्यपि भिन्नः, तेन वायोः सत्यत्वं न आपद्यते, किन्तु वायुः मिथ्या एव, निस्तत्वरूपत्वम् अस्ति वायोः। शिष्येन उक्तम् अस्ति,
वायुः सद्वस्तुनः भिन्नः भिन्नत्वात् असत् इति पूर्वमुक्तम्। अतः इन्द्रियगोचर वायुः इन्द्रियगोचर अगोचर मायायाः भिन्नः अतः सत्यत्वम् इति किमर्थं वक्तुं न शक्यते इति पृष्टः। तस्य प्रश्नस्य प्रतिपक्षहेतुं शिष्यस्य प्रतिपक्षहेतुं दर्शयित्वा आचार्येण स्पष्टरूपेण उक्तम् अस्ति। अत्र निस्तत्त्वरूपत्वस्य एव हेतुत्वम् अस्ति। तेन एव माया कार्यस्यापि नित्यत्वं मायामयत्वं भवति इति उक्तः अस्ति। एतावत् दृष्टवन्तः। अद्य पञ्चाशीतितम श्लोकात् आरभ्य पश्यामः। 85 सदसत्त्वविवेकस्य प्रस्तुत्वात् सचिन्त्यताम् प्रस्तुतत्वात् सचिन्त्यताम्। तदसत्त्वविवेकस्य प्रस्तुतत्वात् सचिन्त्यताम् असतो वान्तरो भेद आस्ताम् तच्चिन्तयात्र किम्। वान्तरो भेद आस्तां तच्चिन्तयात्र किम्। शिष्यः सजातीय भेदस्य चर्चां कर्तुम् इच्छति। माया तथा आकाशः तयोः मध्ये कः भेदः कीदृशः भेदः कीदृशः भेदः न तु कः भेदः कीदृशभेदः सजातीयभेदः भेदत्वम् अस्ति। तद्वत् माया वायोः मध्ये अपि सजातीयभेदत्वं तद्वत् माया वह्नेः अपि सजातीयभेदत्वं तद्विषये चर्चां कुर्मः इति शिष्यः इच्छति वदति। यत् शब्दरूपेण किन्तु अत्र अस्माकं चर्चा विषयः न तु असत् असत् विवेकः मिथ्या मिथ्या विवेक विचारः न कृतः। अत्र सत् असत् विवेकः एव सदसत् विवेक विचारः एव कृतः न तु असत् असत् विवेकः। सजातीय भेद वस्तुनः मध्ये भेदः अस्ति तस्य विवेकः न कृतः। तेन किं प्रयोजनम् अस्ति? प्रयोजनं नास्ति। अत्र प्रकृतः विषयः विवेकः विवेकविचारः सदसतोः एव। अतः एव आचार्येण उक्तः अस्ति सदसत् विवेकस्य प्रस्तुतत्वात् आरब्धत्वात् इत्यतः आरब्धत्वात् प्रस्तुतत्वात् प्रस्तुत इत्युक्ते आरब्धः आरम्भं कृतः तदेव विषयः। अत्र प्रकृतविषयः सदसत् विवेकः विवेकप्रकरणम् इति प्रकरणस्य नाम अपि। सदसतोः विवेकः विचारः अत्र प्रस्तुतः आरब्धः कृतः। तस्मात् तस्मिन् विषये चिन्तनं करणीयम्। अतः सः चिन्त्यताम्। सः विवेकः सदसत् विवेकः विचारः चिन्त्यताम्। चिन्त्यताम् इति कर्मणि प्रयोग चिन्त्यताम्। अवान्तर भेदः अस्ति तत्तु आस्ताम् लेट् इट् बी। असतः असद्वस्तुनः मध्ये भेदः भिन्नता अस्ति एव भवतु। तेन विचारेण किं प्रयोजनं? किमपि प्रयोजनं नास्ति। अत्र तु प्रकृतः विषयः सदसद् विवेकः। सदसद् सद् तथा असत् तयोः
भेदः अस्ति विजातीयभेदः तदेव अतः अत्र प्रस्तुतत्वात् सः चिन्त्यतां सदसत् विवेकः चिन्त्यताम् असतः असद्वस्तुनः अवान्तरभेदः अस्ति एव सजातीय भेद भेदविषये पदार्थानां मध्ये भेदः अस्ति एव भेदाः सन्ति एव अस्तु आस्तां तेन किं प्रयोजनं तेन विवेकेन विचारेण किं प्रयोजनं माया अस्ति माया कारणीभूता जगत् कारणीभूता माया अस्ति जगदपि अस्ति माया कार्यम् अतः शक्तिकार्ययोगो विवेकः विचारः तेन किं भवति किं प्रयोजनं मोक्षः लभ्यते वा न लभ्यते माया शक्तिः माया अव्यक्तमाया सा अपि मिथ्या निस्तत्वरूपता अस्ति निस्तत्वरूपत्वम् अस्ति अतः मिथ्या जगतः अपि मिथ्यात्वम् अस्ति निस्तत्वरूपत्वं मायामयत्वम् अस्ति मिथ्यावस्तुनोः मध्ये भेदाः सन्ति एव तेन विचारेण सः किं प्रयोजनं किमपि प्रयोजनं नास्ति मोक्षः न लभ्यते अत्र मोक्षशास्त्रे तच्चिन्त्य तेन चिन्त्य किं प्रयोजनम् अस्ति असतः विचारेण अवान्तर भेदः अस्ति एव आस्तां भवतु नित्यामित्य विवेकेन प्रयोजन अभावात् तस्मिन् विषये न चिन्तनीयं विचारः न करणीयम् अतः चिन्तया इत्युक्ते तत् चिन्तनेन अत्र किं प्रयोजनं सदसत् विवेकस्य प्रस्तुतत्वात् हेतुः तस्मात् इति पञ्चमी हेतुत्वात् तस्मिन् विषये चिन्त्यतां चिन्तनं करणीयं विचारः कर्तव्यः असतः असद्वस्तुनः मध्ये अवान्तरभेदः अस्ति आस्तां भवतु तच्चिन्तनेन असद्वस्तुनः असतः भेदचिन्तनेन मिथ्यामिथ्य विवेकेन इत्यर्थः मिथ्यावस्तुनोः मध्ये भेदः अस्ति एव यथा रामकृष्ण आम्रवृक्षकानिकेषु तयोः भेदः अस्ति एव चिन्तनेन अत्र किं प्रयोजनम् अत्र इति अस्मिन् शास्त्रे मोक्षशास्त्रे किं प्रयोजनं मोक्षः एव प्रकृतः विषयः विवेकेन मोक्षः वस्तुज्ञानं तेन मोक्षः तदेव प्रयोजनम् अत्र अतः असद्वस्तुनः मिथ्यावस्तुनः विचारेण प्रयोजनं नास्ति अतः आकाशः भवतु वायुः कोऽपि भवतु सर्वाणि मिथ्याभूतानि मायाकार्याणि निस्तत्व रूपत्वमस्ति तेषाम् अतः तत् चिन्तया प्रयोजनं नास्ति इति आचार्येण शिष्यं प्रति उपदिष्टः अस्ति अत्र किमर्थम् अत्र शिष्यः वस्तुनोः भेदः अस्ति इति शिष्येन अत्र विचारः कृतः आरब्धः अतः एव तत्तु अत्र न प्रकृतविषयः तु आत्मानात्मविवेकः वस्तु अवस्तु विवेकः सत् असत् विवेकः तस्मिन् विषये विचारं कुर्मः इति उक्तः अस्ति अत्र आचार्येण टीका न तु शक्तिकार्ययोः इत्युक्ते शक्तिः कारणं कार्य
प्रोडक्ट तयोः उभयोः अपि निस्तत्वरूपतायाम् अविशिष्टायाम् निस्तत्वरूपता अस्ति कारणस्य निस्तत्वरूपत्वं यदि कारणस्य निस्तत्वरूपत्वम् अस्ति कार्यस्य अपि भवति एव निस्तत्वरूपत्वं यदि कारणं मिथ्या भवति कार्यमपि मिथ्या भवति तदेव उक्तमस्ति कारणस्य मिथ्यात्वात् कार्यस्यापि मिथ्यात्वम् अतः व्यक्ताव्यक्तत्वलक्षणः भेदः कुतः इति आशङ्क्य अत्र तद्विचारः प्रस्तुत अनुपयुक्तः इति परिगणयति अनुपयुक्तः न उपयुक्तः अत्र न विचारः तद्विचारः व्यक्ताव्यक्तत्वलक्षणः भेदः कुतः इति शिष्येन यत् आशंका कृता तद्विषये विचारः न प्रस्तुतः अतः विचारः अनुपयुक्तः न उपयुक्तः उपयोगः भवति किमपि प्रयोजनं नास्ति इति आचार्यः परिहरति सदसत्व इति असतः माया असतः इति षष्ठी एकवचनं असतः माया तत्कार्यरूपस्य रूपस्य असतः अवान्तरभेदः अस्ति एव असतः अवान्तरभेदः अस्ति एव भवतु व्यक्तत्व रूपः इत्यर्थः तयोः असतः अवान्तरभेदः असद्वस्तुनः अवान्तरभेदः परस्परभेदः अस्ति एव भवतु तेन विचारेण तच्चिन्तनेन अत्र प्रयोजनं नास्ति इत्यर्थः षडशीतितमः श्लोकः सद्वस्तु ब्रह्मशिष्टोंशो वायुर्मिथ्या यथा वियत् सद्वस्तु ब्रह्मशिष्टो ब्रह्मशिष्टो वायुर्यथा वायुर्यथाव्यत् वासयित्वा चिरं वायोर्मिथ्यात्वं मरुतं त्यजेत वासयित्वा चिरं वायोर्मिथ्यात्वं वायुर्मिथ्यात्वं मरुतं त्यजेत त्यजेत् सद्वस्तु किं तद्वस्तु ब्रह्म ब्रह्मवस्तु ब्रह्म सद्वस्तु वस्तु ब्रह्म एव सद्वस्तु ब्रह्म शिष्टः अंशः वायुः मिथ्या यथा वियत् वासयित्वा चिरं वायोः मिथ्यात्वं मरुतं त्यजेत् सद्वस्तु अंशः किं भवति ब्रह्म भवति एते सर्वे आचार्यस्य प्रयोगः सद्वस्तु अंशः सद्वस्तु शिष्टः अंशः भागः अंशः इत्युक्ते भागः सद्वस्तु ब्रह्म एव शिष्टः अंशः सद्वस्तु ब्रह्म एव ब्रह्म शिष्टः अंशः इति एकं वाक्यं सद्वस्तु ब्रह्म शिष्टः अंशः शिष्टः अवशिष्टः इत्यर्थः अवशिष्टः इत्युक्ते किम् अवशिष्टः मायायाः निस्तत्वरूपत्वम् अस्ति अतः मिथ्या कोऽपि पदार्थः भवतु वस्तु भवतु तत्र सद्वस्तु तदेव शिष्टः ब्रह्म सद्वस्तु अस्तित्वम् अवशिष्ट अंशः आकाशे अवशिष्ट अंशः किं सदंशः ब्रह्म एव वायौ तत्रापि अवशिष्टांशः ब्रह्म एव वायौ यथा आकाशे दृष्टवन्तः
आकाशस्य धर्मः इत्यादयः माया अपि माया सत्त्वरूपताम् अतः मिथ्या इति मिथ्या इति आकाशः मिथ्या कार्यत्वात् कारणीभूता माया अपि आकाशे अनुवर्तते अतः सत्त्वरूपता माया अतः मिथ्या इति। यदि मिथ्यात्व मिथ्यात्व निश्चयेन मिथ्या वायोः अपि दृष्टवन्तः चत्वारः अनन्तरं त्रयः गुणाः इति सप्त गुणाः कारणस्य अपि गुणाः अनुवर्तन्ते सर्वे मिथ्या एव सर्वे मिथ्या ते सर्वे मिथ्या अतः मिथ्यात्व अपगमने इत्युक्ते बुद्धौ एव बुद्ध्या तस्य तेष मिथ्यात्व पदार्थस्य निराकरणे कः अवशिष्टः किम् अवशिष्टः भवति ब्रह्म एव। यथा अस्माकं घट उदाहरणे पुनः दृष्टः घटः अस्ति घटः तु नाम रूपात्मकम् एव अस्ति घटः कारणं मृत् अतः घटः मिथ्या भवति कार्यत्वात् मृत् कारणं मृदपि मिथ्या भवति केन तदपि मृदपि कार्यं भवति तस्यापि कारणमस्ति कारणं किमपि भवतु तत्तु कारणं तु एटम्स् वा मालिक्यूल्स् वा किमपि भवतु तदपि मिथ्या एव तस्यापि कारणमस्ति तस्यापि कारणमस्ति तस्यापि कारणमस्ति इति कृत्वा कः अवशिष्टः अन्ते किम् अवशिष्टः ब्रह्म एव अवशिष्टः अवशिष्टांशः ब्रह्म एव तदेव अत्र उक्तं सद्वस्तु ब्रह्म शिष्टांशः भवति वायौ सदंशः शिष्टः आकाशे सदंशः शिष्टः वह्नौ अपि अग्नौ अपि सदंशः शिष्टः सदंशः एव शिष्टः भवति। एकस्मिन् पदार्थे सद् अंशः अस्ति असत् अंशः अपि अस्ति असत् अंशस्य मिथ्यात्वम् अस्ति अतः तस्य निराकरणं कृत्वा असत् अंशस्य कः अंशः अवशिष्टः भवति अस्तित्व अंशः ब्रह्म एव शिष्टः अंशः भवति तदेव उक्तः अस्ति अत्र सद्वस्तु ब्रह्म शिष्टांशः तस्य कस्यापि निराकरणं कर्तुं न शक्यते यद्यपि प्रार्थनायाम् अस्माभिः उक्तं मा ब्रह्म निराकरोत् कथं निराकरणं कर्तुं शक्यते ब्रह्मणा मम स्वरूपम् अहं ब्रह्म इति अहं ब्रह्म अतः निराकरणं न कर्तुं शक्यते अतः अवशिष्ट अंशः ब्रह्म इति उक्तः अस्ति। अतः वायोः अवशिष्ट अंशः किं ब्रह्म एव अतः वायुः नामरूपात्मकवायुः मिथ्या भवति वायुः मिथ्या भवति यथा वियत् मिथ्या भवति यथा वियत् मिथ्या इति पूर्वं दृष्टं तद्वत् अत्र सद्वायु विवेकं कृत्वा वक्तुं शक्यते वायुः अपि मिथ्या शिष्ट अंशः तु ब्रह्म एव यथा पूर्वं वियत् आकाशः मिथ्या इति निश्चितः कृतः तद्वत् अत्रापि वायुः मिथ्या इति वायुः मिथ्या भवति यथा वियत् तथा वायु वियत् पूर्वं दृष्टः अतः यथा वियत् मिथ्या भवति तथा वायुः अपि मिथ्या भवति वायोः मिथ्यात्वम् अत्र वायोः मिथ्यात्वं वासयित्वा दृढीकृत्वा वासयित्वा इत्युक्ते दृढीकृत्य न तु कृत्वा दृढीकृत्य इति कुकति प्रादयः तेन
समासः दृढीकृत्य दृढं भवति अदृढं दृढं भवति वासयित्वा इत्युक्ते दृढीकृत्वा दृढीकृत्य वासयित्वा दृढीकृत्य कृत्य कृत्य भवति दृढीकृत्वा अपि वक्तुं शक्यते किमर्थं न वासयित्वा दृढीकृत्य वासयित्वा वायोः नित्यार्थं चिरम् इति युक्ते सर्वदा दृढीकृत्य कुत्र बुद्धौ एव तस्य दृढ अवगमनं भवति अथवा अवगमनं बुद्धौ तस्य अवगमनं भवितव्यं बुद्धौ एव अतः बुद्धौ दृढीकृत्य वायोः मिथ्यात्वं दृढीकृत्य वायोः मिथ्यात्वम् इति उक्तमस्ति किल वासयित्वा चिरं वायोः मिथ्यात्वं वासयित्वा चिरं वासयित्वा किं करणीयं मरुतं त्यजेत् वायुं त्यजेत् यथा पूर्वम् आकाशस्य मिथ्यात्वं वासयित्वा आकाशं यथा आकाशस्य त्यागः यथा क्रियते त्यागः इत्युक्ते बुद्धौ एव त्यागः न तु वास्तविक शरीरेण व्यवहारे त्यागः कथं भवति बुद्ध्यात् विचारं कृत्वा त्यागः करणीयः तदेव त्यजेत् इत्युक्ते किं बुद्धौ त्यजेत् यथा पूर्वम् आकाशस्य मिथ्यात्वं दृढीकृत्य आकाशस्य त्यागः कृतः तद्वत् अत्रापि वायुः मिथ्यात्वं चिरं सर्वदा वासयित्वा दृढीकृत्य त्यजेत् तस्मिन् यत् सत्यत्वबुद्धिः अस्ति तं त्यजेत् तत् त्यजेत् इति उक्तः अस्ति त्यजेत् इत्युक्ते किं न तु मरुतं न तु मायाकार्यं पदार्थं सत्यत्वबुद्धि यत् या सत्यत्वबुद्धिः अस्ति वायौ तस्याः त्यागः करणीयः त्यजेत् इति उक्तः अस्ति त्यजेत् त्यागं कुर्यात् तदेव त्यागः शरीरे सत्यत्वबुद्धिः अस्ति तस्य त्यागः एव सन्न्यासः इत्युक्ते किं सन्न्यासः इत्युक्ते त्यागः न कर्मणा न प्रजया धनेन त्यागेनैव अमृतत्वमानशुः त्यागः इति सन्न्यासः तस्य त्यागः करणीयः शरीरस्य कथं शरीरस्य त्यागः त्यागं कर्तुं शक्यते शरीरं विना जीवितमपि न शक्यते कथं शरीरस्य त्यागः भवति त्यागः इत्युक्ते निश्चयं सत्य शरीरस्य शरीरं प्रति या बुद्धिः सत्यत्वबुद्धिः अहम् एतत् शरीरम् इति शरीराभिमानं यत् अस्ति तस्य त्यागः एव सन्न्यासः ज्ञानेन करणीयम् अतः बुद्धौ निश्चितं बुद्धौ तस्य निश्चयः भवति सम्यक् ज्ञानद्वारा निश्चितं भवति तेन बुद्धौ त्यागः करणीयः बुद्धेः त्यागः करणीयः इति तदेव त्यजेत् त्यजिति त्यज् धातुः त्यागः कुर्यात् गीतायाम् अन्तिम अध्याये उक्तः अस्ति यत् अर्जुनेन प्रश्नः तस्य काम्यानां कर्मणां सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः इति त्यागः कः इति तत्र उक्तः अस्ति तत्र कर्मयोग दृष्ट्या उक्तः अस्ति कर्मफलत्यागम् इति कर्मफलत्वे बुद्धि सत्यत्वबुद्धि अस्ति
तस्य त्यागः तगे सः एव त्यागः इति उक्तः। तो ज्ञान विषये सत्यत्व बुद्धि या सत्यत्व बुद्धि अस्ति अवस्तुनि अनात्मनि तस्य त्यागः एव सन्यासः। अत्र सद्वायोः विवेकः विवेकः एव प्रकृतः विषयः। अतः विवेकं विवेकेन विचारं कृत्वा विवेकेन वायोः मिथ्यात्वं दृढीकृत्य वायुः मिथ्या इति बुद्धौ सम्यक् अवगमनं भवति। तेन किं करणीयं? त्यजनीयम्। या बुद्धिः अस्ति सत्यत्व बुद्धिः तस्य त्यागः करणीयः। त्यजेत् इति लिङ्लकारे उक्तः अस्ति। त्यागं कुर्यात् इत्यर्थः। मरुतं त्यजेत्, आकाशं यत् त्यजेत्, तद्वदेव वह्निं त्यजेत्, आपः त्यजेत्, पृथिवीं त्यजेत् इति भूतानि भौतिकानि त्यजेत्। शरीरमपि भौतिक रूपं भौतिक भूतकार्यमेव भौतिकम् एव शरीरं तदपि त्यजेत्। यत् बुद्धिः या बुद्धिः अस्ति सत्यत्व बुद्धिः अनात्मनि त्यजेत् तदेव ज्ञानम् इति। तत्र अतः वस्तुनि अवस्तुनि सद् अंशः ब्रह्म एव अवशिष्यते। अतः बुद्धौ सम्यक् मिथ्यात्वं वायोः प्रतिष्ठाप्य किं करणीयं? वायोः या सत्यत्व बुद्धिः अस्ति तस्य त्यागः करणीयः इति उक्तः अस्ति। टीका फलितम् आह। फलितम् इत्युक्ते रिजल्ट्। किं प्रयोजनम् इति उक्तः अस्ति। सद्वस्तु इति वायौ यः वायौ इति सप्तमी वायौ यः सद् अंशः तद् ब्रह्मस्वरूपं शिष्टः अंशः निस्तत्वादिः वायोः स्वरूपं निस्तत्वादि वायोः स्वरूपं तद् ब्रह्म तदेव शिष्टः अंशः वायौ अपि सः च वायुः निस्तत्वरूपत्वात् आकाशवत् मिथ्या इत्थम् इत्थमिति एवं दस् इत्यर्थः। वायोः मिथ्यात्वं चिरं वासयित्वा चिरं दृढीकृत्य मरुतं त्यजेत्। मरुत् सत्यम् इति या बुद्धिः अस्ति तां बुद्धिं त्यजेत् इति अर्थः। स्पष्टरूपेण उक्ता अस्ति टीकायां। या सत्यत्व बुद्धिः अस्ति तां त्यजेत् इत्यर्थः। 87तमः श्लोकः। चिन्तयेत् वह्निमप्येवं मरुतो न्यूनवर्तिनम्। चिन्तयेत् वह्नि एवं मरुद्धूनवर्तिनम् ब्रह्माण्डावरेण ब्रह्माण्डावरणेष्वेषा न्यूनाधिकविचारणा। ब्रह्माण्डाभरणेष्वेषा न्यूनाधिकविचारणा। अतः पूर्व श्लोकपर्यन्तं ब्रह्मवायु विवेकः चित् वायु विवेकः कृतः। अतः अत्र वह्निः वह्निः इत्युक्ते अग्निः चित् सत् वह्नि विवेकः। चिन्तयेत् चिन्तनं कुर्यात्। किं चिन्तनं? चिन्तयेत् वह्निम् अपि एवम्। अत्र आचार्येण
कश्चित् हेतुः उक्तः पूर्वमपि उक्तः एव तेन निश्चयः सुलभतया निश्चयं सुलभतया कर्तुं शक्यते किं तत् पूर्वं दृष्टं किल न्यूनवर्तित्वम् अधिकदेशवर्तित्वं न्यूनदेशवर्तित्वम् अधिकदेशवर्तित्वम् इति न्यूनदेशवर्तित्वम् इत्युक्ते न्यून इत्युक्ते लेस् न्यूनदेशवर्तित्वम् अधिकदेशवर्तित्वम् यथा आकाशस्य अधिकदेशवर्तित्वम् अस्ति अधिकदेशवर्ती इति वक्तुं शक्यते वर्ती वर्तिन् वर्ती वर्तिनो वर्तिनः अधिकदेशवर्ती अधिकदेशवर्तिनौ अधिकदेशवर्तिनः आकाशस्य आकाशः अधिकदेशवर्ती इति वक्तुं शक्यते अधिकदेशवर्ती इति प्रथमा विभक्ति आकाशः अधिकदेशवर्ती यत् वियत् इति श्रीलिङ्गः तत्र वियत् अधिकदेशवर्ती नपुंसकलिङ्गे वक्तुं शक्यते अकारान्तः एव अधिकदेशवर्ती वियत् वायुः आकाशस्य अपेक्षया वायोः न्यूनदेशवर्तित्वम् अस्ति अतः वायुः न्यूनदेशवर्ती आकाशस्य अपेक्षया अग्निः वायोः अपेक्षया अग्नेः न्यूनदेशवर्तित्वम् अस्ति तथैव उक्तमस्ति अत्र इति एतावत् आपः प्रति चिन्तयेत् एवं मरुतः चिन्तयेत् एवं वह्निम् अग्निं चिन्तयेत् मरुतः एवं वह्निमपि मरुतः न्यूनवर्तिनं चिन्तयेत् एवं मरुतः इति मरुत् अपेक्षया मरुतः इति न तु प्रथमा बहुवचनं मरुतः इति पंचमी मरुतः मरुतो मरुतः पंचमी तथा मरुशब्दे प्रथमा बहुवचनं द्वितीय बहुवचनं षष्ठी पंचमी एकवचनं षष्ठी एकवचनं समानानि रूपाणि एव अतः मरुतः इति अस्ति अत्र मरुतः इति तु प्रथमा अथवा द्वितीया तत् षष्ठी पंचमी मरुतः वायोः इति वायोः अपेक्षया षष्ठी अपि वायोः अपेक्षया मरुतः फ्रम् मरुत् वह्निमपि अथवा षष्ठी अपि वक्तुं शक्यते मरुतः अपेक्षया वक्तुं शक्यते मरुतः भिन्नः मरुतः डिफरेंट फ्रम् पंचमी वा षष्ठी वा मरुतः वह्निमपि चिन्तयेत् वह्निं किं चिन्तयेत् न्यूनवर्तिनं वह्निः न्यूनवर्ती वह्निम् इति द्वितीया विभक्ति न्यूनवर्तिनमपि द्वितीया विभक्ति वायोः अपेक्षया वह्निः इत्युक्ते अग्निः न्यूनवर्ती भवति इत्युक्ते वायोः अधिकदेशवर्तित्वम् अस्ति तदपेक्षया अग्नेः न्यूनदेशवर्तित्वम् अस्ति compared to vayu agni being karya it is less pervasive यथा आकाशस्य अपेक्षया वायोः न्यूनवर्तित्वम् अस्ति इति पूर्वं चिन्तितं तद्वत् अत्रापि अग्नेः न्यूनवर्तित्वम् अस्ति इति चिन्तयेत् मरुतः अपेक्षया वायोः अपेक्षया तद्वत् एव अग्नेः अपेक्षया अपः न्यूनवर्तित्वम् अस्ति अपः अपेक्षया पृथिव्याः न्यूनवर्तित्वम् अस्ति इति एतावत् इति न्यूनवर्तित्वम् अस्ति न्यूनवर्तित्वम् अस्ति भवतु तेन किं न्यूनवर्तित्वात् सत्यत्वं नापद्यते
न्यूनवर्तित्वात् फाइनैट् न्यूनवर्तित्वात् तदेव किल पूर्वं किल न्यूनवर्तित्वात् तत्तु तत् सद्वस्तु न भवति। यद्यपि आकाशस्य अधिकदेशवर्तित्वम् अस्ति तथापि आकाशस्यापि सर्वव्यापी किं ब्रह्म आकाशस्यापि अधिकदेशवर्तित्वम् अस्ति तस्यापि कोऽपि पदार्थः नास्ति अतः एव ब्रह्म सर्वव्यापी इति। अतः तेन हेतुना अत्र उक्तः अस्ति यथा वायोः न्यूनदेशवर्तित्वम् अस्ति आकाशस्य अपेक्षया अत्र वायोः अपेक्षया अग्नेः अपि न्यूनवर्तित्वम् अस्ति इति न्यूनदेशवर्तित्व विचारेण अपि मिथ्यापदार्थ ज्ञानं भवति। मिथ्यात्वस्य निश्चितं कर्तुं शक्यते। एतद् उक्तमस्ति कुत्र ब्रह्माण्डावरणेषु एषा इति अत्र टीकायाम् उक्तः न इति न जानामि किन्तु उक्तः अस्ति कस्मिन् पुराणे ब्रह्माण्डपुराणे तत्र उक्ताः सन्ति। ब्रह्माण्डपुराणे न्यूनदेशवर्तित्वम् अधिकेशवर्तित्वम् इति यथा पंचभूतानि तेन क्रमेण आकाशात् आरभ्य न्यूनदेशवर्तित्वम् अस्ति भूतानाम् इति अत्र तस्मिन् पुराणे उक्ताः सन्ति। ब्रह्माण्ड आवरणेषु ब्रह्माण्ड पुराणम् अपि वक्तुं शक्यते अथवा ब्रह्माण्ड इत्युक्ते जगति पृथिवी आरभ्य यदि पृथिव्याः न्यूनदेशवर्तित्वम् अस्ति पृथिव्याः अपेक्षया पृथिव्या अपः अधिकदेशवर्तित्वम् अपः अपेक्षया इति आकाशस्य पर्यन्तम् अधिकदेशवर्तित्वम् अस्ति किन्तु आकाशस्यापि अधिकदेशवर्तित्वम् अस्ति। तत्र शब्द अधिकदेशवर्तित्वम् इति यद्यपि शब्देन उच्चार्यते तथापि तत्तु सर्वव्यापी। तत्र देशः कुत्र अस्ति सर्वं ब्रह्म एव इति तत्र इति आवरणेषु इति प्रति आवरणेषु न्यून अधिक भावः न्यूनाधिक विचारणा इति न्यून अधिक विचारणा इत्युक्ते चिन्तना इत्यर्थः इति चिन्तनं एतादृशी चिन्तनं कृतम् अस्ति ब्रह्माण्डाभरणेषु इत्युक्ते जगति अथवा ब्रह्माण्डपुराणेषु एतादृशी चिन्तना विचारणा कृता अस्ति इति आचार्यः अत्र ब्रह्माण्डपुराणे यत् उक्तं तत् तेन तत् उक्तमस्ति अत्र ब्रह्माण्डवर्णेषु अथवा ब्रह्माण्ड इत्युक्ते ब्रह्माण्डः एव जगत्येव जगति एतादृश न्यूनम् अधिक अल्पं बहु इति भेदाः सन्ति। अतः चिन्तना विचारणा करणीया इति एतादृशा विचारणा करणीया ब्रह्माण्ड आवरणेषु ब्रह्माण्डादि स्थानेषु तत्र
एतावत् एतादृशी विचारणा चिन्तनं करणीयम् इति। टीका वायो उक्तं विचारं तेजस्यापि इति अतिदिशति। अतिदेशः कृतः अस्ति आचार्येण। चिन्तयेत् इति। ननु सद्वस्तुनि एकदेशस्थाः तद् पूर्वं दृष्टं किल सद्वस्तुनि एकदेशस्था माया। अतः मायायाः न्यूनदेशवर्तित्वम् अस्ति। मायायाः न्यूनदेशत्वं माया तु कारणं भवति। माया कारणीभूत मायायाः अपि न्यूनदेशवर्तित्वं। तत्र किं वक्तव्यं माया कार्यस्य कार्याणां न्यूनदेशवर्तित्वम् एव। तत्र इत्यादिना वेदादीनाम् आकाशादीनां पंचभूतानां न्यून अधिक भावः उक्तः। सः लोके क्वापि न क्वापि दृश्यते इति आशंक्याः ब्रह्मांड इति न न्यूनदेशित्वं न्यून अधिक भावः यत् उक्तः लोके न दृश्यते इति कोऽपि वदति। यदि वदति तर्हि उक्तः अस्ति सः तु अनुभवगोचरः। न्यून अधिक भावः तु अनुभवगोचरः। अनुभवेन सिद्ध्यति एव। अनुभवेन ज्ञातुं शक्यते। अस्माकम् अनुभवगोचरः एव। आकाशः अधिक देश आकाशस्य अधिकदेशवर्तित्वम् अस्ति। तत्तु वयं जानीमः। अस्माकम् अनुभवः पृथिव्याः आकाशवत् न तु तस्य अधिकदेशवर्तित्वम् अस्ति। तदपि अनुभवगोचरः। तत्तु अनुभवगोचरः। अतः अत्र शास्त्रं न आवश्यकं। शास्त्रं विना अपि अनुभवेन अनुभवगोचरेण एव वक्तुं शक्यते। न दृश्यते इति आशंका अस्ति। तस्य निवारणद्वारा आचार्येण उक्तं ब्रह्मांड आभरणेषु न्यूनाधिक विचारणा चिंतना करणीया। तत्तु अनुभवगोचरः एव। न्यूनाधिक भावः वेदादीनाम् आकाशादीनाम् आकाशवायुति पंचभूतानां न्यून अधिक भावः इत्युक्ते न्यूनदेशित्वम् अधिकदेशित्वं तेषां तु अनुभवगोचरः। अतः क्वापि न दृश्यते इति वक्तुं न शक्यते। इति आशंका कृता चेत् तस्य निवारणार्थं तस्य आचार्यः अत्र उक्तः अस्ति। किम् उक्तः अस्ति? ब्रह्मांड आवरणेषु न्यूनाधिक विचारणा एषा अस्ति एव। यथा चिन्तना अस्ति एव। यथा चिन्तना इति विचारणा चिन्तना अनुभवगोचरम् अस्ति एव। अतः यथा वायोः न्यूनदेशित्वं तद्वत् अग्नेः अपि न्यूनदेशित्वम् अस्ति। तेन किं भवति? तेन न्यूनदेशित्वात् तस्य तदपि प्रकल्पितः। तदेव सम्बन्धः। न्यूनदेशित्वात् प्रकल्पितः। तदपि प्रकल्पितः कल्पितः। अधिष्ठानं तत्र अस्ति। तस्मिन् अधिष्ठाने अन्यपदार्थस्य कल्पना तदेव प्रकल्पितः इति। तत् अग्रिमश्लोके उक्तः अस्ति। तत् आगामिकक्षायां पश्यामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। धन्यवादः। धन्यवादः गुरुजी। धन्यवादः जी। धन्यवादः जी। धन्यवादः शरणजी। धन्यवाद ईशान जी। धन्यवादः।
धन्यवादः जी। ಧನ್ಯವಾದ.